इदानीं रामेश्वरं प्रति गमनमार्गे पाम्बन् सेतुः, पाम्बन् पालं, पाम्बन् ब्रिड्ज् इति जनाः वदन्ति, तत्र अस्मि अहं। बहु दीर्घसेतुः एव। 2.02 किलोमीटर् दीर्घः सेतु, समुद्रसेतुः एव। भारते बहुकालं सर्वोत्तमः दीर्घः सेतुः आसीत् पाम्बन् सेतुः। एतस्य रैल्वे इत्युक्ते रैल्यानसेतुः पूर्वमासीत्। तद् 14,90 वर्षे ब्रिटिश् जनाः एव निर्माणं कृतवन्तः। भारतदेशस्य मुख्यभागं तत्र अस्ति। अत्र रामेश्वरम् इति द्वीपः अस्ति। द्वीपस्य बन्धनं भारतदेशस्य मेन्ल्याण्ड् एतस्य कार्यनिर्वहणमेव रैल् यानसेतुः करोति। तदनन्तरं 88,90 वर्षे 1988 इति वर्षे अत्र कार्यान लोकयान सञ्चारस्य कृते रोड् ब्रिड्ज् मार्गसेतुः अपि निर्माणम् अभवत्। टु 2010 पर्यन्तं तस्मिन् समये एव बाण्ड्रावर्ली सीलिङ्ग् समुद्रसेतोः निर्माणम् अभवत्। तावत् पर्यन्तं भारते सर्वोत्तमः दीर्घः सेतुः, समुद्रसेतुः एव पाम्बन् सेतुः। अत्र बे आफ् बेङ्गाल् इति रामेश्वरं, तदनन्तरं रामेश्वरस्य अन्ते अस्ति धनुष्कोडी इति स्थानं। धनुष्कोडीतः किञ्चित् समुद्रं यदि वयं रामसेतुः तस्मिन् काले रामायणे लिखितं, रामायणे अस्ति, रामसेतोः श्रीलङ्का, लङ्का इति राज्यमस्ति। अत्र नौकायाः कृते दूरे पश्यतु, एतस्य तत्र द्वारमस्ति, द्वारम् उपरि गच्छति, तदनन्तरं नौका अधः गच्छति। इदानीं सेतोः शक्तिक्षयम् अभवत्, रैल् यानसेतोः शक्तिक्षयम् अभवत्। अतः इदानीं रैल् गमनम् इदानीं स्थगनम् अभवत्। भारतीय रैल्वे औद्योगिककार्यालयतः एकवर्षपूर्वमेव इदानीं रैल् यानस्थगनम् अभवत्। अत्र गमनागमनं नास्ति। इदानीं शाक्तीकरणं भवति, रैल् यानस्य शाक्तीकरणं भवति। नूतन रैल् यानसेतोः निर्माणम् इदानीम् अत्र ते कुर्वन्तः सन्ति। पश्यतु, पुरातन रैल् यानसेतोः अधः अस्ति, नूतन रैल् यानसेतोः तत्र दूरे अस्ति। इदानीं तत्र एलेक्ट्रिफिकेशन्, वैद्युतीकरणम् अत्र भवति। इदानीं पुरातन रैल् यानसेतोः समुद्रो मध्ये रैल् गमनागमनं नास्ति, तद् स्थगनं कृतवन्तः। अत्र सी वाटर् कोरोशन् भवति, अतः एतस्य मेण्टेनेन्स् सर्वं बहु कष्टमेव। है वेलोसिटि, है विण्ड् वेलोसिटि, है सैक्लोन् प्रोन् एरिया इति अहं पठितवान्। अतः एतस्य इंजिनियरिंग किंचित् क्लिष्टमेव। डॉक्टर ई श्रीधरन् तस्य
नेतृत्वेन एव एतस्य सर्वं कार्यं भारतसर्वकारीयः कृतवन्तः कृतवान् इति अहं पठितवान्. एतस्य पुरातन सेतोः शाक्तीकरणं, नूतन रोड् मार्गस्य सेतोः निर्माणं सर्वं डॉक्टर श्रीधरन् महोदयः एवं कृतवान्. अग्रे अस्ति रामेश्वरं द्वीपः, तदनन्तरं धनुष्कोडिस्थानं. किञ्चित् समयानन्तरम् अहं तत्र गच्छामि. पूर्वमपि अहं दर्शितवान्. पुरातनसेतोः अत्र अस्ति, नूतनसेतोः निर्माणं रैल्यानस्य एव तत्र किञ्चित् समीपे एव. इदानीं तस्य निर्माणपूर्तीकरणं न अभवत्. अत्र पुरातन रैल्यानमार्गे यानस्य इत्युक्ते नौका, बृहत् नौकाः आगच्छन्ति, तेषां कृते संविधानमस्ति, तद् उपरि गच्छति. पश्यतु, सर्वं ब्रिटिश् जनाः एव 14,90-तमे वर्षे 1914 मध्ये कमीशन् कृतवन्तः. तद् उपरि गच्छति. अहं किञ्चित् क्लोसप् कृत्वा दर्शयामि. पश्यतु, एतत् सर्वम् उपरि गच्छति. उपरि गत्वा अधः नौकाः गच्छन्ति पुरातन रैल्यानेन यानमार्गे सेतोः मध्ये. नूतनस्य इदानीं बाण्ड्रावर्ली सीलिङ्ग् एतादृशमेव. पश्यतु, तत्र इदानीं ते निर्माणं कुर्वन्तः सन्ति. निर्माणं पूर्णं न अभवत्. इदानीम् अत्र अहं पूर्वमपि उक्तवान्, रैल् मार्गे धनुष्कोडी रामेश्वरं गमनम् इदानीं स्थगनम् अभवत्. पुरातन रैल् सेतोः शक्तिक्षयम् अभवत्. नूतन रैल्यानसेतोः निर्माणं पूर्णं न अभवत्. अतः एव तत्रापि नौकायाः कृते ते इदानीं संविधानं निर्माणं कुर्वन्तः सन्ति. एतस्य कृते मया सह अनिल् महोदयः अस्ति. अनिल् महोदय आङ्ग्लेयभाषायां मलयाळभाषायां किञ्चित् तस्य मलयाळभाषायां रामेश्वरम् इति कार्यस्य उपरि एतस्य सेतोः विषयं किञ्चित् वदति एव. महोदय, you are a civil engineer from electricity board. Can you tell me a little bit about this place Rameshwaram? Why is it so pious to people from Bharat Khanda, and also about the speciality of this bridge and the engineering mechanics behind it? Longest rail. It's about a 2 kilometer long. It is originally constructed by British people, and later it is damaged. So environmental challenges there, become very corroded. Because of the seawater. Okay. Due to the seawater and the climate. And the big challenge is how to maintain this rail bridge. Road bridge is of course concrete, rested on concrete pillars. There is not much problem, but the rail bridge is a big challenge. So during the corrosion of some span, this rail bridge was renovated by pioneer Sri E. Sridharan with the record time, and he has fulfilled the obligation of Government of India to complete it within few years. Now it is maintenance is going on. Again some span they have noticed some corrosion. They are again doing some maintenance work there. This rail bridge is connecting mainland of India to Rameshwaram Island. The temple is situated in Rameshwaram Island, and this that corner of the island is Dhanushkodi. It is an abandoned city. During the cyclone it was washed out, and some only sand dunes are noticed there. And from Dhanushkodi, this Sri Lanka is only few meters from Rameshwaram, and it is believed that Sri Ram during war crossed this
ocean from Dhanushkodi to Sri Lanka. धन्यवाद महोदय, धन्यवादः.